नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। प्रथम अधिकरणं समाप्तम्। इदानीं तृतीयपादे द्वितीयम् अधिकरणं खलु। इतः प्रभृति किं चलति इत्युक्तौ एक एव मार्गः अनेकविशेषणविशिष्टः इत्युक्तं खलु। नाम एकत्र अर्चिरादिमार्गः श्रुतः। नाम तेर्चिषम् अभिसम्पद्यन्ते अर्चिषोहः आपूर्यमाणम् अचलप्रतिष्ठम् इति रीत्या प्रथमतः अर्चिः सम्पद्यन्ते, ज्वालायां गच्छन्ति, तदनन्तरम् अहः अहनि नाम अहरधिष्ठान देवता वर्तते खलु, तेषां हस्ते गच्छति, तदनन्तरम् अन्यत्र इति क्रमेण तत्तन्मार्ग प्रणाड्य ब्रह्मलोकं गच्छति इति वक्तव्यं खलु। तत्र क्रमः कः वर्तते, प्रथमतः कुत्र सम्पद्यते, तदनन्तरं कुत्र कुत्र गच्छति इति इदानीम् अनन्तराधिकरणेषु स एव विचारः विचार्यते, स एव विषयः विचार्यते। अतः किञ्चित् तथा पश्यन्तु, तथा नूतनः विषयः कोऽपि न भवति, तथापि त्यक्तव्योऽपि विषयः न भवति। अयं कश्चन तादृशः विषयः भवति। अत्र क्रमः कः वर्तते इति ज्ञातव्यं। स एव अत्र मुख्यः भवतु। वायुवधिकरणं वायुमब्दात् अविशेषविशेषाभ्याम् इति प्रथमतः सूत्रं। केन पुनः सन्निवेशविशेषेण गतिविशेषणानाम् इतरेतरविशेषणविशेष्यभावः इति तदेतत् सुहृद्भूत्वा आचार्यः ग्रथयति। आचार्यः सुहृद्भूत्वा सुहृद्दृष्ट्या स्वयमेव ग्रथयति। नाम तत्र अनेकविशेषणविशिष्टः अयं मार्गः इत्युक्तं खलु। तत्र विशेष्यं किं, विशेषणानि कानि सन्ति, विशेषणानाञ्च क्रमः कः इत्येतत् सर्वं सुहृद्भूत्वा स्वयमेव आचार्यः अत्र वदति। अत्र यद्यपि अत्र पक्षप्रतिपक्षादिकं दृश्यते, किन्तु तत् स्वयं कल्पितमेव। अत्र अन्यः नूतनः पूर्वपक्ष, नाम यथा साङ्ख्यपक्षः इतिवत् कश्चन नियतः पूर्वपक्षी कोऽपि न भवति, स्वयमेव आचार्यः विचारं कृत्वा उपस्थापयति इति। स एतं देवयानं पन्थानम् आपद्य अग्निलोकम् आगच्छति, स वायुलोकं, स वरुणलोकं, स आदित्यलोकं, स इन्द्रलोकं, स प्रजापतिलोकं, स ब्रह्मलोकम् इति कश्चन क्रमः अत्र प्रतिपादितः। स एतं देवयानं पन्थानम् आपद्य, आसाद्य इति क्वचित् वर्तते। नाम देवयानं पन्थानम् आगत्य अयं जीवः उपासकः प्रथमतः कुत्र गच्छति, आपद्य अग्निलोकम् आगच्छति, अग्निलोकं प्रथमतः आगच्छति, तदनन्तरं वायुलोकं, वरुणलोकम्, आदित्यलोकं, इन्द्रलोकं, प्रजापतिलोकम्, अन्ते ब्रह्मलोकम् इति कश्चन क्रमः अत्र प्रतिपादितः कौशीतक्यां, कौशीतकीब्राह्मणे वर्तते इति। कौशीतकिनां देवयानः पन्थाः पठ्यते। तत्र अर्चिः अग्निलोकशब्दौ तावत् एकार्थौ ज्वलनवचनत्वात् इति नात्र सन्निवेशक्रमः कश्चित् अन्वेष्यः। इदानीम् अर्चिः नाम ज्वाला, ज्वाला नाम अग्निः, अग्निलोकं नाम अग्निर्देवता इत्येव उक्तं भवति। एवञ्च अर्चिः अग्निलोकम् इत्यनयोः पदयोः विशेषः कोऽपि नास्ति इति कृत्वा कः प्रथमतः आगच्छति इति न वक्तव्यम्। अर्चिः अग्निलोकम् उभयम् एकमेव, अतः तत्र विचारो नास्ति। तदनन्तरं गच्छामः।
वायुस्तु अर्चिरादौ वर्त्मनि अश्रुतः कथम् अस्मिन् कथमस्मिन् स्थाने निवेशयितव्यः इति उच्यते। इदानीमत्र कः विचारणीयः तर्हि इत्युक्तौ अग्निलोकम् आगच्छति स वायुलोकम् इति वायुलोकः मध्ये श्रुतः। अर्चिरादिमार्गे वायुलोकः न श्रुतः। इदानीम् अर्चिरादिमार्गः एव प्राधान्येन ग्राह्यः इति पूर्वम् अधिकरणे सूचितं खलु। मम अर्चिरादिमार्गः सर्वत्र श्रुतः। अतः अर्चिरादिमार्गप्रतिपादकं वाक्यं यद्वर्तते तत् प्राधान्येन स्वीकृत्य तत्र वाक्यान्तरे श्रुतानां विशेषाणां योजना कर्तव्या। एवञ्च प्रकृते अर्चिः इत्यनन्तरं वायुलोकः न श्रुतः अर्चिरादिमार्गे। तर्हि कुत्र वायुलोकस्य निवेशः कर्तव्यः इति आलोचना अत्र कर्तव्या। तत्र पश्यतु, तेर्चिषमेव अभिसंभवन्ति अर्चिषोहः अह्न आपूर्यमाणपक्षात् यान् षडुदङ्गेति मासांस्तान्। तत्र मासेभ्यः संवत्सरं संवत्सरादादित्यम् इत्यत्र संवत्सरात् पराञ्चम् आदित्यादर्वाञ्चं वायुम् अभिसंभवन्ति। वायुम् अब्दात्। अत्र सूत्रे पश्यतु, वायुम् अब्दात्। अब्दः नाम संवत्सरं, नाम संवत्सरादूर्ध्वम् आदित्याच्च पश्चात् तयोरन्तराले वायोः निवेशः कर्तव्यः। अत्र अर्चिरादिमार्ग प्रतिपादकं वाक्यमस्ति, जागरूकतया पश्यतु। ते नाम ते उपासकाः अर्चिषमेव अभिसंभवन्ति, नाम अर्चिः अग्निलोकं प्राप्नुवन्ति, अग्निं प्राप्नुवन्ति। तदनन्तरम् अर्चिषः अहः, अर्चिरनन्तरम् अहः अहरधिष्ठानदेवतां प्राप्नुवन्ति। अह्न आपूर्यमाणपक्षम्, आपूर्यमाणपक्षं नाम पक्षविशेषं, शुक्लपक्षं, आपूर्यमाणपक्षं, पूर्यमाणपक्षः, तत्र क्षयः भवति खलु, कृष्णपक्षे क्षयः, आपूर्यमाणपक्षो नाम शुक्लपक्षः। एवञ्च अहरनन्तरं शुक्लपक्षं गच्छन्ति, नाम शुक्लपक्षाधिष्ठातृदेवतां गच्छन्ति। तदनन्तरम् आपूर्यमाणपक्षादनन्तरं षडुदङ्गेति मासांस्तान्, षट् उदङ्मासाः ये सन्ति तान् मासान् प्राप्नुवन्ति एते उपासकाः। मासेभ्यः संवत्सरं, षण्मासानन्तरं नाम उत्तरायणमासप्राप्त्यनन्तरं मासेभ्यः संवत्सरं प्राप्नुवन्ति। संवत्सरात् आदित्यम् इति वर्तते। संवत्सरात् साक्षात् आदित्ये गतः अत्र अर्चिरादिवाक्ये। अतः तत्र संवत्सरात् आदित्यम् इत्येतयोः अन्तराळे, संवत्सरात् आदित्ययोश्च मध्ये, संवत्सरादित्ययोश्च मध्ये वायुलोकस्य निवेशः कर्तव्यः इति अत्र अधिकरणे निर्णयः कृतः। वायुम् अब्दात् अविशेषविशेषाभ्याम् इति तत्र हेतुः। तत्र उच्यते किमिति, संवत्सरात् पराञ्चम् आदित्यादर्वाञ्चं वायुम् अभिसंभवन्ति, कस्मात् अविशेषविशेषाभ्यां, तथा हि स वायुलोकम् इत्यत्र अविशेषोपदिष्टस्य वायोः श्रुत्यन्तरे विशेषोपदेशो दृश्यते। अत्र अविशेषेण उक्तः वायुः, कुत्र स देवयानं पन्थानम् आसाद्य इति अग्रे पूर्वम् अस्माभिः पठितं खलु। अग्निलोकम् आगच्छति स वायुलोकं सवर्णलोकम् इति। स वायुलोकम् इत्यत्र क्रमः तत्र न निर्दिष्टः, अन्यत्र तु विशेषतया क्रमः निर्दिष्टः। एकत्र तु अविशेषेण श्रुतस्य वायोः, अन्यत्र विशेषः अवगम्यते, श्रूयते। तथा हि किमस्ति, यदा वै पुरुषोऽस्माल्लोकात् प्रैति स वायुमागच्छति तस्मै स तत्र विजिहीते, यथा रथचक्रस्य खं तेन स ऊर्ध्वमाक्रमते स आदित्यमागच्छति इति। इदानीं तत्र किमस्ति, यदा वै पुरुषः अस्माल्लोकात् प्रैति, पुरुषः नाम उपासकः पुरुषः यदा अस्माल्लोकात् प्रैति ऊर्ध्वं गच्छति तदा स वायुमागच्छति, वायुं प्राप्नोति। वायुप्राप्त्यनन्तरं किं भवति, स तत्र विजिहीते यथा रथचक्रस्य खं। तत्र किं भवति, क्वचित् एवं श्रूयते,
नाम अण्डवत् सर्वं इदम् आवृतं भवति। तत्र रथचक्रस्य मध्ये नाभिः भवति खलु, नाभिस्थले एकं छिद्रं भवति। तथा अल्पं छिद्रं भूमण्डलस्य नाम महद्भूमण्डलं नाम एवं वक्तव्यं। अण्डवत् किञ्चित् इदानीम् अस्माकं भूग्रहः दृश्यते खलु, अयं केवलं ग्रहविशेषमात्रं, किन्तु भूविस्तीर्णम् इतोपि वर्तते इति वदन्ति। नाम भूलोकः इति इतोपि सर्वे ग्रहाः सर्वं मिलित्वा भूलोकः इति किञ्चित् उच्यते। भवतु किञ्चित् तत्र सीमा काचन भवति, तत्र अल्पं छिद्रं भवति। इदं तादृश अल्पछिद्रात् बहिः एते उपासकाः गच्छन्ति। बृहदारण्यके भवताम् उपनिषद्भाष्यं सञ्जातं वा? उपनिषद्भाष्यपाठः कदाचित् बृहदारण्यके तत्र तृतीये अध्याये अयं विचारः आगच्छति। अश्वमेधयाजिनः कुत्र गच्छन्ति इति विचारणा अवसरे तत्र भूमण्डलस्य परिमितिं किञ्चित् उक्त्वा तत्र अण्डकपालः कश्चन वर्तते, तत्र मध्ये छिद्रमेकं वर्तते। तत् छिद्रात् वायुद्वारा एते बहिर्गच्छन्ति इति तत्र निरूपितं बृहदारण्यके। अल्पं छिद्रं किञ्चित् भवति, तादृशछिद्रद्वारा नाम वायुं प्रविश्य वायुद्वारा छिद्रात् बहिर्गच्छन्ति इति। तथा यथा रथचक्रस्य खं छिद्रं, तथा अस्य कपालस्य ब्रह्माण्डकपालस्य किञ्चित् छिद्रं भवति। तादृशछिद्रात् वायुं प्राप्य बहिर्गच्छन्ति, वायुमाश्रित्य बहिर्गच्छन्ति, गत्वा च आदित्यम् आगच्छति इति अवगतं। नाम आदित्यात् प्राक् वायुः अत्र पठितः, अतः संवत्सरानन्तरम् आदित्याच्च प्राक् अनयोर्मध्ये वायुलोकः नाम वायोः निवेशः कर्तव्यः इति निर्णयः अत्र कृतः अविशेषविशेषाभ्याम् इति। एतस्माद् वायोः पूर्वत्वदर्शनात् विशेषात् अब्दादित्ययोः अन्तराले वायुर्निवेशयितव्यः। कस्मात् पुनः अग्नेः परत्वदर्शनात् विशेषात् अर्चिषः अनन्तरं वायुः न निविश्यते, नैषोऽस्ति विशेषः इति वदामः। ननु उदाहृता श्रुतिः। भवतु अत्र मध्ये कश्चन संशयः आगतः। भवतु आदित्यात् प्राक् वायोर्निवेशः इति एतां श्रुतिम् आश्रित्य भवद्भिः निर्णयः कृतः, किन्तु अत्र पूर्वपठिते वाक्ये पन्थानम् आपद्य अग्निलोकम् आगच्छति स वायुलोकम् इति अग्निलोकादुत्तरं वायुलोकः पठितः खलु श्रुत्यन्तरे। तर्हि तत् श्रुतिवशात् अग्निलोकादनन्तरं नाम अर्चिषः अनन्तरं वायोः निवेशः कुतः न स्यात्? श्रुत्यन्तरमादाय आदित्यात् पश्चादेव कुतः स्यात्? अग्नेरनन्तरं नाम अग्नेः अतीव उत्तरं कुतः न स्यात्? तथा निवेशः कुतः न स्यात् इति संशये सति सा श्रुतिः अग्निलोकम् आगच्छति वायुलोकं सवर्णलोकम् इत्यत्र क्रमः न प्रतिपाद्यते। क्रमप्रतिपादिका श्रुतिः कोऽपि नास्ति तत्र। तदेव पश्यतु। स एतं देवयानं पन्थानम् आपद्य अग्निलोकम् आगच्छति स वायुलोकं सवर्णलोकम् इति श्रूयते खलु उच्यते। केवलः अत्र पाठः पौर्वापर्येण अवस्थितः, नात्र क्रमवचनः कश्चित् शब्दोऽस्ति। पदार्थोपदेशन मात्रं यत्र क्रियते एतञ्च आगच्छति इति खलु। तत्र किमुक्तं? देवयानं पन्थानम् आपद्य अग्निलोकम् आगच्छति स वायुलोकम् इत्युक्तं। तदनन्तरमिति वा तस्मादिति वा अग्निलोकादिति वा किमपि तत्र क्रमवाचकः शब्दः कोऽपि तत्र नास्ति। क्रमवाचकः शब्दः कोऽपि तत्र नास्ति। अतः तत्र किं वक्तव्यं? क्रमप्रतिपादकश्रुतेरभावात्
अर्चिषः अग्निलोकादनन्तरं वायोः निवेशः इत्यत्र इयं श्रुतिः न प्रमाणम् इति ज्ञायते खलु। केवलं तत्र पाठमात्रं नाम पाठक्रमः दृश्यते, तत्र श्रौतक्रमः न दृश्यते। अत्र पश्यतु। मास इतरत्र पुनः वायुप्रत्ययेन रथचक्रमात्रेण छिद्रेण ऊर्ध्वमाक्रम्य आदित्यमागच्छति इति अवगम्यते क्रमः। तत्र क्रमप्रतिपादकक्रमः नाम पाठक्रमो नाम क्रमतः पाठः। अत्र तु क्रमपाठः वर्तते, तदपेक्षया आर्थक्रमः बलवान् वर्तते। आर्थक्रमः कथं ज्ञायते नाम सः वायुमागत्य वायुबल नाम वायुमाश्रित्य वायुबलात् सः आदित्यलोकं गच्छति इति तत्र स्पष्टं कश्चन स्पष्टतया आर्थः क्रमः कश्चन उपलभ्यते, आम् न वा? अतः तादृश आर्थक्रमं बुद्धौ संस्थाप्य आदित्यात् प्राक् अब्दात् च अनन्तरं वायोः निवेशः कर्तव्यः इति अत्र निर्णयः कृतः। तस्मात् सूक्तम् अविशेषविशेषाभ्याम् इति। वाचसनेनस्तु मासेभ्यो देवलोकं देवलोकादादित्यम् इति समामनन्ति। तत्र आदित्य अनन्तर्याय देव वायुमब्दात् इति तु छन्दोगश्रुत्यपेक्षया उक्तम्। वाजसने शाखायां मासेभ्यः देवलोकं देवलोकादादित्यम् इति वायुलोकमिति किमपि नास्ति मध्ये। आदित्यर्याय देवलोकाद्वायुम् अभिसम्भवेयुः। देवलोकात् वायुलोकद्वारा आदित्यम् इति मध्ये तत्र योजना नाम समानार्थकत्वं स्यादिति सर्वासां श्रुतीनाम् एकार्थवत्वाय। वायुमब्दादिति तु छन्दोगश्रुत्यपेक्षया उक्तं, छान्दोग्यश्रुतिं दृष्ट्वा तथा उक्तम्। नाम अत्र इदानीम् अब्दात् इत्युक्तं, अब्दात् नाम संवत्सरादिति। अत्र किमुक्तं? मासेभ्यः संवत्सरं, संवत्सरात् देवलोकं, देवलोकादनन्तरं वायुलोकम् इति वक्तव्यम् अत्र। किन्तु वायु संवत्सरादनन्तरं तत्र केवलं छान्दोग्यश्रुतिं बुद्धौ कृत्वा देवलोकं, देवलोकाद् वायुलोकं, वायुलोकादादित्यम् इत्येव क्रमः वक्तव्यः। अन्यत्र श्रुतिष्वपि अयमेव अर्थः दृश्यते इति। वादसनेयकयोस्तु एकत्र देवलोकः न विद्यते, परत्र संवत्सरः। तत्र श्रुतिद्वयप्रत्ययात् उभावपि उभयत्र ग्रथयितव्यौ। तदेव अस्माभिः पूर्वमेव चिन्तितं खलु। यत् मार्गे, यस्मिन् मार्गप्रतिपादकवाक्ये यत्र यः विशेषः न श्रूयते सः विशेषः वाक्यान्तरात् ग्राह्यः इति। छान्दोग्यश्रुतौ देवलोकः न दृश्यते, मासेभ्यः संवत्सरं संवत्सरात् आदित्यम् इति वर्तते। अत्र देवलोकः न दृश्यते। वाजसनेयके तु मासेभ्यः देवलोकं देवलोकात् आदित्यम् इति वर्तते, तत्र संवत्सरशब्दः नास्ति। अतः वाजसनेयके संवत्सरशब्दः ग्राह्यः, छान्दोग्ये देवलोकशब्दः ग्राह्यः इति। एवं रीत्या सर्वासां श्रुतीनाम् एकवाक्यता सम्पादनीया। तत्रापि माससम्बन्धात् संवत्सरः, पूर्वः पश्चिमः देवलोकः इति वक्तव्यम्। इदं सर्वम् अतिरिक्तं सर्वं समानम्, सर्वत्र एवमेव कर्तव्यं। मासेभ्यः संवत्सरं, संवत्सरात् देवलोकं, देवलोकात् वायुलोकं, वायुलोकात् आदित्यलोकम् इत्येव क्रमः वक्तव्यः भवतु। अयं क्रमः अवगतः खलु? अग्रे गच्छामः। आमाचार्य। आमाम्।
तथा गच्छामि, मध्ये शङ्का भवति चेत् पृच्छन्तु। अस्तु तडित् आचार्य। भवतु। तडितोधिवरुणः सम्बन्धात् आदित्यात् चन्द्रमसं चन्द्रमसो विद्युतम् इत्यस्याः विद्युतः उपरिष्टात् सवर्णलोकम् इत्ययं वरुणः सम्बध्यते। अस्ति हि सम्बन्धः विद्वद्वरुणयोः। भवतु। अत्र किमस्ति? आदित्यात् चन्द्रमसं चन्द्रमसो विद्युतम् इति छान्दोग्ये अर्चिरादिमार्गप्रतिपादकश्रुतिः। आदित्यात् चन्द्रमसं चन्द्रमसो विद्युतम् इत्यस्याः विद्युतः उपरिष्टात् सवर्णलोकम् इत्ययं वरुणः सम्बध्यते। कुत्र नाम अत्र वाक्यद्वयं बुद्धौ संस्थापनीयम्। प्रथमं वाक्यम् अर्चिरादिप्रतिपादकं वाक्यं छान्दोग्यस्थं किमिति? तेर्चिषम् अभिसम्पद्यन्ते अर्चिषोहः अह्न आपूर्यमाणपक्षम् आपूर्यमाणपक्षात् यान् षडुदङ्गेति मासांस्तान् मासेभ्यः संवत्सरं संवत्सरादादित्यम् इति रीत्या अर्चिरादिमार्गप्रतिपादकं वाक्यं छान्दोग्ये विद्यमानम् एकं बुद्धौ स्थापनीयं। द्वितीयं तु वाक्यं स एतं देवयानं पन्थानम् आपद्य अग्निलोकम् आगच्छति, स वायुलोकं, स वरुणलोकं, स आदित्यलोकं, स इन्द्रलोकं, स प्रजापतिलोकं, स ब्रह्मलोकम् इति वाक्यद्वयं बुद्धौ स्थाप्यते चेत् अधिकरणत्रयं गच्छति अत्र। अवगतम्? एतद् वाक्यद्वयं तु अवश्यं बुद्धौ स्थापनीयं भवतु। अत्र वायुलोकपर्यन्तं विचारः कृतः खलु। इदानीं वरुणलोकस्य कुत्र निवेशः कर्तव्यः इति। वायुलोकस्य आदित्यात् परं पश्चात्, आदित्यात् पश्चादेव वायुलोकस्य निवेशः कृतः। इदानीं वरुणस्य कुत्र निवेशः इत्यत्र आदित्यात् चन्द्रमसं चन्द्रमसो विद्युतं विद्युतः अनन्तरं वरुणलोकस्य निवेशः इति अत्र उच्यते। तडितः अधि वरुणः सम्बन्धात्। तडित् नाम विद्युत् खलु। विद्युत् इत्यस्यैव तडित् इत्युच्यते। तडितः अधि विद्युतः अनन्तरं वरुणः, वरुणस्य निवेशः कुतः? सम्बन्धात्। तत्रैव इत्यस्याः विद्युतः उपरिष्टात् सवरुणलोकम् इत्ययं वरुणः सम्बध्यते। अस्ति हि सम्बन्धः विद्वद्वरुणयोः। यदि हि यदा हि विशाला विद्युतः तीव्र एकवारं पठतु। तत्र दोषाः सन्ति वाक्ये, कश्चन पठतु। यदि हि विशाला जीमूतोदरेषु अधि हि विशालाः विद्युतः तीव्रस्तन्नियतनिर्घोषाः। विद्युतः अनन्तरं किमस्ति? तीव्र विशालाः विद्युतः तीव्रस्तनितनिर्घोषाः। तीव्रस्तनितनिर्घोषाः, सम्यक्। तत्र किमस्ति? यदा इदानीम् आकाशे यदा तीव्रस्तनितनिर्घोषाः, तीव्र शब्दं कुर्वन्तः विद्युतः विशालाः यदा प्रादुर्भवन्ति तदा किं भवति? तदा वृष्टिः आगच्छति, वा न वा? नाम प्रथमतः विद्युत्, तदनन्तरं वरुणः, नाम वृष्टिरूपेण वरुणः आगच्छति, जलम् आगच्छति इति। विद्युतः अनन्तरं वरुणः दृश्यते खलु। अत्र लोके लोके तथा क्रमः वर्तते खलु। विशालाः विद्युतः तीव्रस्तनितनिर्घोषाः जीमूतोदरेषु प्रनृत्यन्ति यदा अथ आपः प्रपतन्ति, तदा आपः उपरिष्टाद् आगच्छन्ति इति क्रमः तत्र लोके दृश्यते। विद्योतते स्तनयति वर्षिष्यति वा, छान्दोग्ये वर्तते। विद्योतते स्तनयति वर्षिष्यति। स्तनयति इत्युक्तौ शब्दादिकं करोति, वर्षिष्यति इति च ब्राह्मणम्। अपाञ्च अधिपतिः वरुणः इति श्रुतिस्मृतिप्रसिद्धिः खलु। अपाम् अधिपतिः वरुणः। वरुणादधि इन्द्रप्रजापति न भवतु। एतावत्पर्यन्तं किं सञ्जातं? तडितः अधि, तडितः अनन्तरं वरुणलोकस्य निवेशः इति वर्तते। वरुणानन्तरम् इन्द्रः प्रजापतिश्च स्थानान्तराभावात्, स्थानान्तरं किमपि नास्ति इति कृत्वा वरुणादनन्तरम् इन्द्रः, इन्द्रानन्तरं प्रजापतिः, पाठसामर्थ्यात् तथा निवेशः क्रियते। आगन्तुकत्वादपि वरुणादीनाम् अन्ते एव निवेशः
वैशेषिकस्थानाभावात् विद्युच्च अन्त्या अचिरादौ वर्त्मनि आगन्तुकानाम् अन्ते निवेशः इति एकः न्यायः। इदानीं वोट् कृतं वा भवद्भिः? वोट् कर्तुं यदा तत्र गच्छामः पोलिङ्ग् बूत् मध्ये, तदा कुत्र निवेश्यते? अग्रे गच्छन्तु इति अग्रे प्रेष्यते वा? न खलु, अन्ते एव निवेश्यते। अन्ते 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 तिष्ट्वा लैन् तः गन्तव्यम्। आगन्तुकानाम् अन्ते निवेशः। यः मध्ये आगच्छन्ति ते अन्ते एव तेषां निवेशः भवति। लैन् एवं चलति, तद् मध्ये आगतः उपरि अग्रे गच्छतु इति कोऽपि न वदति। तत्र लैन् मध्ये तिष्ठतु, अन्ते तिष्ठतु इत्येव वदन्ति। इति लौकिकः न्यायः। इदानीम् एतेषां वायुवादीनाम् आगन्तुकानाम् अन्ते निवेशः। अर्चिरादिमार्गे विद्युत् अन्तिमं वर्तते, अतः तदनन्तरं क्यू मध्ये वरुणादीनां निवेशः कृतः त्रयाणां। वरुणः, इन्द्रः, प्रजापतिः इति। आगन्तुकानाम् अन्ते निवेशः इति न्यायात् तेषां पृथक् स्थाननिर्देशः कुत्रापि न कृतः, अतः तथा वक्तुं शक्यते इति। भवतु, इदमपि अधिकरणं सम्पन्नम्। इदानीम् आतिवाहिकाधिकरणम्। इदं किञ्चित् ज्ञातव्यम्। आतिवाहिकाधिकरणं भवतु। तेष्वेव अर्चिरादिषु संशयः। किम् एतानि मार्गचिह्नानि उत भोगभूमयः अथवा नेतारः गन्तॄणाम् इति अयं मुख्यः विषयः इदानीं विचार्यते। एतावत्पर्यन्तं कुत्र कुत्र निवेशः इति प्रतिपादितं खलु। इदानीं तत्र अर्चिषः ते अर्चिषम् अभिसम्भवन्ति, अर्चिषोहः, अह्न आपूर्यमाणपक्षम् इत्यादिकं सर्वं वर्तते। तावत्पर्यन्तं तथा क्लेशः नास्ति। यदा तु अह्न आपूर्यमाणपक्षाद्यान् षड्गङ्गेति संवत्सरात् संवत्सरानन्तरं कुत्र गच्छति? संवत्सरात् वायुलोकं न, संवत्सरात् देवलोकं, देवलोकात् वायुलोकं, वायुलोकात् आदित्यलोकम् इति तत्र तत्र लोकेषु गच्छति खलु। तत्र संशयः। इदानीं लोकशब्दः तत्र श्रूयते। तल्लोकं गच्छति इत्युक्तौ किं कर्तुं गच्छति? तत्र लोकं गत्वा भोगानुभवार्थमेव गच्छति खलु। इदानीम् अत्र ज्योतिष्ठोमयागं कृत्वा स्वर्गलोकं गतः। कुतः गच्छति स्वर्गलोकं? तत्र भोगम् अनुभोक्तुमेव गच्छति। केवलं तत्र गत्वा प्रत्यागन्तुं न गच्छति खलु। एतावत् ज्योतिष्ठोमयागं कृत्वा नाम तथा धनं नाम सर्वं कृत्वा अतीव आयाससाध्यं तत् कर्म कृत्वा कुतः गच्छति? तत्र भोगार्थमेव। एवञ्च यत्र लोकशब्दः श्रूयते, लोकशब्दः फलवाचकः इति कृत्वा तत्र भोगम् अनुभोक्तुमेव गच्छति इति भवति, तथा बुद्धौ भवति। एवञ्च एते उपासकाः देवादिलोकं गच्छन्ति इत्युक्तौ तत्र भोगानुभवार्थं गच्छन्ति वा इति प्रथमतः बुद्धौ आगच्छति। अथवा मार्गचिह्नमात्रं, नाम इतः कल्कत्ता आगन्तव्यं, कथं गन्तव्यम् इत्युक्तौ इतः एवं गच्छतु, बेङ्गलूर् गच्छतु, बेङ्गलूर्तः तथा गच्छतु इति कश्चन मध्ये मार्गचिह्नानि उच्यन्ते खलु। तथा मार्गचिह्नमात्रम् अत्र प्रतिपादितं वा? नाम भूलोकात् ब्रह्मलोकं गन्तुं मध्ये मार्गचिह्नान्येतानि इति वक्तव्यं वा? उत भोगभूमयः वा नेतारः गन्तॄणाम्? अथवा एते सर्वेपि नेतारः सन्ति। नाम अग्निलोके कः वर्तते? देवताविशेषः अग्निदेवः वर्तते। सः अग्निदेवः अमुं जीवं स्वीकृत्य अनन्तरं अन्यस्मै प्रयच्छति। कस्यचित् तत्र आपूर्यमाणपक्ष नाम शुक्लपक्षस्य अहरधिष्ठानदेवता वर्तते खलु, देवतां यच्छति। सा देवता स्वीकृत्य अन्यस्मै ददाति, सः अन्यस्मै इति रीत्या एते नेतारः सन्ति। उपासकानां नेतारः ब्रह्मलोक प्रापकाः सन्ति इति वा? तत्र कोटित्रयम् आगतं खलु। नाम भोगभूमि प्रश्नः अस्ति वा?
अत्र आतिवाहिकः नाम आतिवाहिकः नाम नेता नेतारः इति तत्र प्रातः उक्तं खलु यदा अस्माभिः अमरनाथ वा केदारनाथ वा यदा गम्यते तदा अत्र किञ्चित् संस्थाप्य केचन उपरि नयन्ति खलु केचन तथा भवन्ति तत्र धनं स्वीकृत्य नयन्ति ते आतिवाहिकाः इति कथ्यन्ते इतः देशान्तरं नयन्ति उपरि संस्थाप्य एवं एतेपि आतिवाहिकाः के देवताः अत्र अग्निलोकम् इत्यादिकम् उक्तं खलु तत्र लोकः इत्युक्तौ तत्र लोके यः वसति अग्निर्देवता सः अभिप्रेतः नाम अग्निलोकं गच्छति कुतः गच्छति सः तस्मान् नयति अग्निर्देवः तस्मात् नाम तथा क्रमेण नयति इति इत्यभिप्रायः भवतु तदेव पश्यामः अत्र कोटित्रयम् उपस्थितं वर्तते मार्गचिह्नान्येतानि इति वा भोगभूमयः इति वा अथवा गन्तॄणां नेतारः इति वा इति कोटित्रयं तत्र उपस्थितं वर्तते तत्र विचारणा क्रियते तत्र मार्गलक्षणभूताः अर्चिरादयः इति तावत् प्राप्तं नाम मार्गचिह्नान्येव एतानि इति तावत् प्राप्तं तत्स्वरूपत्वात् उपदेशस्य पश्यतु अत्र यथा हि लोके कश्चित् ग्रामं नगरं वा प्रतिष्ठासमानः अनुशिष्यते गच्छ इतस्त्वम् अमुं गिरिं ततः न्यग्रोधं ततः नदीं ततो ग्रामं नगरं वा प्राप्स्यसि इति अवगतं नाम इतः ग्रामान्तरं गच्छति ग्रामान्तरं गतव्यं चेत् कथं वक्तव्यम् इतः एवं गच्छतु तत्र नदी आगच्छति नद्याः अनन्तरं तथा सीधा गम्यते चेत् तत्र एकः वटवृक्षः आगच्छति तदनन्तरं रैट् स्वीकरोतु तथा गच्छतु तत्र एकः इदम् आगच्छति न्यग्रोधवृक्षः आगच्छति इत्यादिकं तत्र उच्यते खलु तद्वदेव अत्रापि उपदेशः वर्तते कथं उपासकस्य पूर्वमेव श्रुतिः उपदिशति मरणानन्तरं प्रथमतः अर्चिस्सम्पन्नो भवति अर्चिषि सम्पन्नो भवसि त्वं तदनन्तरं तस्मात् तत्र गच्छ वायुलोक तत्र गच्छ ततः आदित्यलोकं गच्छ इति तत्र मार्गचिह्नानि प्रदर्शितानि इति अवगम्यते उपदेशस्य तथा वर्तते रूपम् उपदेशस्य आकृतिः तथा वर्तते इति वदन्ति अतः मार्गचिह्नान्येव अत्र उपदिश्यन्ते इति एवमिहापि अर्चिषोहः अन्नः आपूर्यमाणपक्षम् इत्याद्याः इतः तत्र गच्छ ततः तत्र गच्छ इत्येव वदति श्रुतिः अथवा भोगभूमयः इति प्राप्तं तथा हि लोकशब्देन अज्ञादीन् अनुबध्नाति अग्निलोकम् आगच्छति इत्यादि अस्माभिः चिन्तितं खलु तत्र लोकशब्दश्रवणात् भोगभूमयः एते इति अवगम्यन्ते अतः भोगभूमयः इत्येव भवतु लोकशब्दश्च प्राणिनां भोगायतनेषु भाष्यते मनुष्यलोकः पितृलोकः देवलोकः इति मनुष्यलोकः इत्युक्तौ मनुष्याणां भोगदायकः लोकः नाम मनुष्यफलम् इति पितृलोकः देवलोकः तं सर्वमपि नाम भोगभूमित्वेन प्रसिद्धस्यैव लोकशब्देन व्यवहारः भवति लोके एवमेव अत्रापि अग्निलोकं वायुलोकम् इति लोकशब्दश्रवणात् ते भोगभूमयः इति वा भवतु तथा च ब्राह्मणम् अहोरात्रेषु ते लोकेषु सज्जन्ते लोकेषु सज्जन्ते नाम तत्र युक्ताः भवन्ति तत्र आनन्दम् अनुभवन्ति इतिवत् दृश्यते तत्र अहोरात्रेषु तत्र वसन्ति इति तस्मात् न अतिवाहिकाः अर्चिरादयः आतिवाहिकाः इति एते अर्चिरादयः ये श्रूयन्ते ते मार्गचिह्नानि इति वा भवतु अथवा भोगभूमयः इति वा भवतु आतिवाहिकाः इति परं मास्तु कुतः तथा न वक्तव्यम् इति चेत् तत्र समाधानम् उच्यते अर्चिरादयः अचेतनत्वादपि एतेषाम् आतिवाहिकत्व अनुपपत्तिः
चेतना हि लोके राजनियुक्ताः पुरुषाः दुर्गेषु मार्गेषु अतिवाह्यान् अतिवाहयन्ति। हम्म। अत्र आतिवाहिकाः नाम के इति पृष्टं खलु, अत्रैव अस्ति, पश्यतु। नाम दुर्गमार्गेषु नाम दुर्गप्रदेशाः केचन भवन्ति खलु, तत्र राजनियुक्ताः केचन तिष्ठन्ति। ते किं कुर्वन्ति, तत्र ये आगच्छन्ति तान् अतिवाहयन्ति, नाम इतस्ततः प्रापयन्ति। ते आतिवाहिकाः। ते चेतनाः खलु लोके दृष्टाः, लोके चेतनाः एव आतिवाहिकत्वेन दृष्टाः। अतः अत्रापि आतिवाहिकाः इत्युक्तौ चेतनाः भवेयुः, किन्तु अर्चिरादयः अचेतनजडपदार्थाः सन्ति, तेषां कथम् आतिवाहिकत्वम्, अतः आतिवाहिकाः इति मास्तु इति प्राप्ते तत्र उच्यते। एवं प्राप्ते ब्रूमः आतिवाहिकास्तल्लिङ्गात् इति सूत्रं, सिद्धान्तसूत्रम्। आतिवाहिकाः एव एते भवितुमर्हन्ति। कुतः? तल्लिङ्गात्, तथा लिङ्गदर्शनात्। हेतुः तथा दृश्यते। लिङ्गं नाम अर्थवाददृष्टं वाक्यं लिङ्गम् इति कथ्यते। अवगतं खलु? नाम वस्तुतः लिङ्गम् इत्यत्र हेतुः इति व्यवहारः वर्तते, युक्तिः हेतुः इति। किन्तु यत्र मीमांसायां लिङ्गशब्दप्रयोगः, तत्र द्वेधा प्रयोगः भवति, सामर्थ्यं। द्वितीयं तु अर्थवादोन्नीतं वाक्यं। किञ्चित् अर्थवादे किञ्चित् काचन युक्तिः, काचन कथा वा काचन एतद् उपपादकं वाक्यं किञ्चित् भवति खलु, तत् लिङ्गम् इति व्यवह्रियते। तत्र पश्यतु। तथा हि चन्द्रमसो विद्युतं तत्पुरुषः अमानवः स एतान् ब्रह्म गमयति इति वर्तते। अत्र जागरूकतया पश्यतु। इति सिद्धवद् गमयितृत्वं दर्शयति। तद्वचनं तद्विषयमेव तद्वचनं तद्विषयमेव उपक्षीणम् इति चेत् न प्राप्तमानवत्वनिवृत्तिपरत्वाद् विशेषणस्य। यद्यर्चिरादिषु पुरुषाः गमयितारः प्राप्ताः ते च मानवाः, ततः युक्तं तन्निवृत्त्यर्थं पुरुषविशेषणम् अमानवः इति भवतु। तत्र किमस्ति, अत्र इयं युक्तिः अतीव जागरूकतया द्रष्टव्यं। किञ्चित् भ्रामकं भवति। चन्द्रमसो विद्युतं तत्पुरुषो अमानवः स एतान् ब्रह्म गमयति। अस्माभिः पूर्वं चिन्तितं खलु, अर्चिरादिमार्गे अन्ते विद्युत् वर्तते। विद्युतः अनन्तरं तत्र किमपि न उक्तम्, अतः तत्र वरुणलोकस्य एवं इन्द्रलोकस्य प्रजापतिलोकस्य क्रमशः निवेशः उक्तः। तदनन्तरं किं भवति इत्युक्तौ तत् पुरुषः अमानवः कश्चन पुरुषः भवति। सः अमानवः पुरुषः एतान् उपासकान् ब्रह्म गमयति। ब्रह्म प्रति एतान् उपासकान् अमानवः पुरुषः गमयति। नाम किम् अवगम्यते? विद्युत्पर्यन्तं केचन गमयितारः सन्ति, ते च मानवाः। तदनन्तरं यः गमयिता आगच्छति सः अमानवः इति। अवगतं? नाम तावत्पर्यन्तमेव मानवानां स्थितिः, नाम इन्द्रप्रजापतिलोकपर्यन्तमेव मानवानां परिसमाप्तिः। तदनन्तरं मानवाः न भवन्ति, अमानवाः। नाम तदनन्तरं मुक्ताः इत्येव चिन्तयन्तु। अनावृत्तिः इति अस्ति खलु तल्लोकं गतानाम्, अतः एवं चिन्तयन्तु। तदनन्तरं जीवत् नाम अजीवाः, अमानवाः इत्युक्तौ अजीवाः, तेषां जीवत्वं नास्ति। तथा केचन चेतनः पुरुषाः सन्ति, येषां मानवत्वं नाम जीवत्वं नास्ति, ते तादृशाः ते ब्रह्म गमयन्ति इति। एवञ्च अत्र एवम् अवगम्यते, विद्युतः अनन्तरं, नाम विद्युतः अनन्तरम् इत्युक्तौ इन्द्रप्रजापतिलोकानन्तरम् अमानवः पुरुषः गमयिता इति श्रवणात् ततः प्राक् सर्वेपि मानवाः एव गमयितारः। नाम पूर्वं गमयितारः सन्ति, ते च मानवाः। इदानीं
यः गमयति स तु अमानवः इति। अन्यथा तन्न वक्तव्यम् अमानवः पुरुषः इति अमानवविशेषणम् अनर्थकं स्यात् खलु। आ, एवञ्च पूर्वं गमयितृत्वेन मानवाः सन्ति, इदानीम् अमानवः गमयति इति निर्देशार्थं तत्र अमानवविशेषणम् उपपद्यते इत्येव अस्य ग्रन्थस्य अभिप्रायः। तत्र पश्यतु, तथा हि चन्द्रमसो विद्युतं तत्पुरुषः अमानवः स एतान् ब्रह्म गमयति इति सिद्धवद् गमयितृत्वं दर्शयति श्रुतिः। तद्वचनं तद्विषयमेव उपक्षीणम् इति चेत् नाम तत्रैव नाम गमयिता विद्युतः अनन्तरमेव अस्ति इति स्वीकरोतु, ततः प्राक् गमयिता नास्ति भोगभूमयः एव एते इति स्वीकरोतु, तत्रैव उपक्षीणत्वं भवतु चेत् तथा नास्ति। अमानवविशेषणवैयर्थ्यात् न प्राप्तमानवत्वनिवृत्तिपरत्वाद् विशेषणस्य। यद्यर्चिरादिषु पुरुषाः गमयितारः प्राप्ताः ते च मानवाः ततः युक्तं तन्निवृत्त्यर्थं पुरुषविशेषणम् अमानवः इति। अतः आतिवाहिकाः एते अर्चिरादयः सर्वेपि आतिवाहिकाः इत्येव इति ज्ञायते। अवगतं खलु अयं विषयः अवगतः? अत्रैव तदनन्तरं सूत्रं पठामः। ननु तत् लिङ्गमात्रम् अगमकं न्यायाभावात् नैष दोषः। नाम अत्र किमस्ति एतावत्पर्यन्तं यदुक्तं तत् लिङ्गमात्रं, नाम क्वचित् तथा दृष्टम् अर्थवादे तथा किञ्चित् श्रुतम्। अर्थवादे श्रुतं वाक्यं केवलमादाय युक्तिं विना निर्धारयितुं न शक्यते। नाम युक्तिः अपेक्षते, युक्तिर्वा श्रुतिर्वा अपेक्ष नाम तत्र अर्थवादे एकं वाक्यं श्रुतमित्येतावन्मात्रेण तल्लिङ्गं प्रमाणत्वेन स्वीकृत्य कश्चन अर्थः कल्पयितुं न शक्यते चेत् तत्र युक्तिरपि अस्ति इति इदानीम् आरभ्यते सूत्रम्। उभयव्यामोहात् तत्सिद्धेः, उभयव्यामोहात् तत्सिद्धेः इति। एतावत् अर्चिरादिमार्गगाः ते देहवियोगात् संपिण्डितकरणग्रामाः इति अस्वतन्त्राः अर्चिरादीनाम् अपि अचेतनत्वात् अस्वातन्त्र्यम् इत्यतः अर्चिराद्यभिमानिनः चेतनाः देवताविशेषाः अतियात्रायां नियुक्ताः इति गम्यते। उभयव्यामोहात् तत्सिद्धेः, उभयव्यामोहात्, व्यामोहात् नाम व्यामोहः मोहः, मोहः नाम किं? जडत्वं, जडभावस्यैव मोहः इति कथ्यते खलु। एवञ्च उभयव्यामोहात्, उभयोरपि जडत्वात्। इदानीं मृतः पुरुषः कथं भवति? पिण्डीकृतकरणग्रामः, चेतनता न भवति। नाम यदा पुरुषः मृतः भवति, इतः देवलोकान्तरं यदा गच्छति, तदा मध्ये तस्य करणग्रामस्य सर्वस्यापि पिण्डीभावः भवति। नाम सः चेतनवत् न भवति। कोमा पेशेंट व्हील चेयर मध्ये भवति चेत् यथा भवति तथैव भवति। एवञ्च प्रकृतेपि एते उपासकाः इतः ब्रह्मलोकं गच्छन्ति खलु, तत्र मध्ये इतः ब्रह्मलोक गमनपर्यन्तं व्हील चेयर मध्ये कोमा पेशेंट वत् तिष्ठति केवलं। तत्र करणग्रामः कार्यं न करोति, तत्र शरीरं किमपि नास्ति, सूक्ष्मशरीरमात्रं कार्यकारी न भवति। तद् ज्ञायते खलु। स्थूलशरीरं नास्ति चेत् केवल सूक्ष्मशरीरं कारणशरीरं वा कार्यं न करोति। इदानीं स्थूलशरीरं तस्य नष्टं, तत्र ब्रह्मलोके नूतनं शरीरं तस्य आगच्छति, तावत्पर्यन्तं सः अचेतनः तिष्ठति। ओके, एवमस्ति स्थितिः। एकं निमेषं तिष्ठतु। एवञ्च मध्ये इदानीं सम्पिण्डितकरणग्रामः अयं जातः। इदानीं पश्यतु, कस्यचित् नाम चेतनावस्था नास्ति, अयम् अचेतनः सञ्जातः अयं चेतनोऽपि जीवः स्थूलशरीराभावात् सम्पिण्डितकरणग्रामः सन् अचेतनः सञ्जातः। इदानीं तत्र अर्चिरादिमार्गोऽपि अचेतनः वर्तते।
यः गन्ता जीवः सोऽपि अचेतनः, मार्गः यः वर्तते सोऽपि अचेतनः इति उभयव्यामोहात् उभयोरपि जडत्वात् तत्सिद्धेः, तत् नाम आतिवाहिकत्वसिद्धेः। उभयोर्मध्ये एकः कश्चन एको वा चेतनः अपेक्षते खलु। इदानीं कश्चन व्हील् चेर् मध्ये उपविष्टः, तं नेतुं कश्चन अपेक्षते, सोऽपि जडश्चेत् कथं गच्छति अयम्, अयं तु कोमापेक्षते, स्वयं गन्तुं न प्रभवति, तं नेतुम् अन्यः कश्चन अपेक्षते, सः सम्यक् स्यात्, सः चेतनवत् स्यात्, तदा एव नेतुं शक्नोति। अतः जीवः इदानीम् अचेतनावस्थायां वर्तते इति कृत्वा अर्चिरादयः एते जीवं गमयन्ति, आतिवाहिकाः इति सिद्ध्यति इति अत्र अभिप्रायः। तदेव पश्यतु, एतावत् अर्चिरादिमार्गगाः ते देहवियोगात् सम्पिण्डितकरणग्रामाः इति अस्वतन्त्राः, ते स्वातन्त्र्येण गन्तुं न प्रभवन्ति, सम्पिण्डितकरणग्रामाः देहवियोगात्। अर्चिरादीनामपि अचेतनत्वात् अस्वातन्त्र्यम्, अर्चिरादयः अपि मार्गविशेषाः अचेतनत्वात् तेषामपि अस्वातन्त्र्यम् इत्यतः अर्चिराद्यभिमानिनः चेतनाः देवताविशेषाः अतियात्रायां नियुक्ताः इति गम्यते। एवञ्च एते अर्चिरादयः चेतनाः एव, ते अतियात्रायां नाम अस्य यात्रायाम्, उपासकस्य यात्रायां आतिवाहिकत्वेन नियुक्ताः। यथा राज्ञा केचन नियुक्ताः भवन्ति, तथा ब्रह्मणा एते नियुक्ताः इति गम्यते। लोकेऽपि हि मत्तमूर्च्छादयः सम्पिण्डितकरणाः परप्रयुक्तवर्त्मानः भवन्ति। लोके मत्तमूर्च्छादयः तथैव खलु, परप्रयुक्तवर्त्मानः, परे अन्ये आगत्य तान् नयन्ति। अनवस्थितत्वादपि अर्चिरादीनां न मार्गलक्षणत्वोपपत्तिः। अनवस्थितत्वात् नाम अत्र पश्यतु, अत्रैव अस्य विवरणं दीयते। न हि रात्रौ प्रेतस्य अहस्वरूपाभिसम्भवः उपपद्यते। इदानीं यदि मार्गः, एतानि मार्गलक्षणानि, तर्हि किं स्यात्, रात्रौ मृतस्य अहनि गन्तव्यं भवति। रात्रौ मृतः अहनि दिवायां कथं गच्छति, निरीक्षणं कर्तव्यं, तत्तु नोपपद्यते इति पूर्वमेव अस्माभिः चिन्तितं खलु। अतः तत्र किं वक्तव्यम्, अहरभिमानिनी देवता वर्तते तत्र, सा च देवता रात्रावपि सुलभा, रात्रावपि वर्तते। एवञ्च तं जीवम् उपासकम् अहरभिमानिनी देवता नयति इति तु वक्तुं शक्यते, सुलभमस्ति, तत्र उपपद्यते। तदेव पश्यतु। अतः अत्र मार्गचिह्नानि इति वक्तुं न शक्यते, आतिवाहिकाः इत्येव वक्तव्यम्। न हि रात्रौ प्रेतस्य अहस्वरूपाभिसम्भवः उपपद्यते, न च प्रतिपालनम् अस्ति इत्युक्तं पुरस्तात्, पूर्वमेव प्रतिपालनं निरीक्षणं नास्ति इति पूर्वमेव उक्तं। ध्रुवत्वात् तु देवतात्मनां नायं दोषः भवति। देवतात्मनां तु ध्रुवत्वात् नाम सदा भवन्ति देवतात्मानः, अतः अयं दोषः नागच्छति। अर्चिरादिशब्दिता च एतेषाम् अर्चिराद्यभिमानित्वाद् उपपद्यते। भवतु अर्चिः नाम तत्र जडपदार्थे सः शब्दः श्रूयते खलु, अर्चिः इत्युक्तौ ज्वाला इति पदार्थे, जडमये पदार्थे सः शब्दः प्रयुज्यते खलु इत्युक्तौ तद् अर्चिरभिमानिनी नाम जडपदार्थरूपा या ज्वाला, तादृशज्वालाभिमानिनी या देवता, अग्निर्देवता यः वर्तते, तस्य तद्वाचकत्वम् उपपद्यते खलु। इदानीं वयं सर्वे मनुष्याः इति कथ्यन्ते। कुतः वयं मनुष्याः नाम मनुष्यात् जातः इति कृत्वा मनुष्यः इति वक्तव्यम्। मनुष्यात् कः जातः, शरीरमिदं जातम्, अयं देहः मनुष्यात् जातः, नाहं मनुष्यात् जातः, अतः नाहं मनुष्यः इति वक्तव्यम्। किन्तु अहं मनुष्यः इति मयि मनुष्यशब्दप्रयोगः कथं सम्भवति, मनुष्यशरीराभिमानित्वात् अहं मनुष्यः खलु।
मनुष्य शरीराभिमानित्वात् अहं मनुष्यः तद्वत् अर्चिराद्यभिमानित्वात् देवतायाः अर्चिशब्दवाच्यत्वम् सर्वत्र एवमेव वक्तव्यम् इत्यादि अर्चिषोहः इत्यादि निर्देशस्तु आतिवाहिकत्वेपि न विरुध्यते अर्चिषा हेतुना अहरभिसम्भवन्ति अन्हा हेतुना आपूर्यमाणपक्षम् अत्र पुनः आगच्छति अर्चिषः अहः इदानीं तत्र मार्गवत् श्रूयते इत्युक्तं खलु सन्देहः वर्तते वा कोऽपि भवतु नास्ति आचार्य अर्चिषोहः इत्यत्र अर्चिषः नाम अर्चिः नाम बेङ्गलूरुतः अमुं नगरं गच्छति ततः तन्नगरं गच्छति इतिवत् अत्र दृश्यते खलु अर्चिषः अहः अह्न आपूर्यमाणपक्षम् इति दृश्यते खलु इत्युक्तौ तत्र हेतुना इति वक्तुं शक्यते अर्चिः इति हेतुना अहनि गच्छति नाम अहरभिमानि देवतायां गच्छति तद्धेतुना अन्यत्र गच्छति इति हेतुपरत्वेपि अत्र संभवति अयं शब्दः उपपद्यते अर्चिषा हेतुना अहरभिसंभवति अन्हा हेतुना आपूर्यमाणपक्षम् तथा च लोके प्रसिद्धेष्वपि आतिवाहिकेषु एवं जातीयकः उपदेशः दृश्यते गच्छत्वम् इतः बलवर्माणं ततः जयसिंहं ततः कृष्णगुप्तम् एते सर्वे आतिवाहिकाः बलवर्मा इति एकः आतिवाहिकः इतः त्वं बलवर्माणं गच्छ ततः जयसिंहम् इति अपरम् आतिवाहिकं गच्छ तदनन्तरं कृष्णगुप्तम् इति अपरम् आतिवाहिकं गच्छ इति आतिवाहिकेष्वपि एवं प्रयोगः दृश्यते खलु तद्वत् प्रकृतेपि अह्न आपूर्यमाणपक्षम् आपूर्यमाणपक्षात् षड्दङ्गेति मासांस्तान् इति यदि प्रयोगः उपपद्यते आदिवाहिकपरत्वेपि अपि च उपक्रमे तेर्चिरभिसंभवन्ति इति सम्बन्धमात्रम् उक्तं न सम्बन्धविशेषः कश्चित् उपसंहारे तु स एतान् ब्रह्म गमयति इति सम्बन्धविशेषः आतिवाहिकत्वलक्षणः उक्तः तत्र पश्यतु तेर्चिषम् अभिसंभवन्ति नाम अर्चिषि सम्बन्धं प्राप्नुवन्ति इति सम्बन्धः उक्तः एते उपासकाः अर्चिः सम्बन्धं प्राप्नुवन्ति इति प्रथमतः उक्तं कीदृशः सः सम्बन्धः इति तत्र नोक्तम् अन्ते सः विशेषः उक्तः अतिवाह्यातिवाहिकत्वरूपः सम्बन्धः अयम् अतिवाह्यः सः आतिवाहिकः इति तत्र सम्बन्धविशेषः अन्ते निरूपितः स एव पूर्वत्रापि योजनीयः भवति अन्ते निर्दिष्टस्य सम्बन्धविशेषस्य सम्बन्धसामान्येपि योजना कर्तव्या इति बहुत्र दृश्यते तेन स एव उपक्रमेपि निर्धार्यते उपसंहारे यः दृष्टः सः उपक्रमेपि निर्धार्यते यतः उपक्रमे विशेष अश्रवणात् अन्ते विशेषश्रवणात् अतः अन्ते श्रुतस्य विशेषस्य उपक्रमेपि योजना क्रियते संपिण्डितकरणत्वादेव गन्तॄणां न तत्र भोगसम्भवः भोगभूमित्वमपि न सम्भवति अतः भोगार्थं किमपेक्षते स्थूलशरीरम् अपेक्षते स्थूलशरीरम् एतेषां नास्ति एते अचेतनावस्थायां सन्ति अचेतनावस्थायां तेषां भोगः कथं सम्भवति अतः भोगभूमित्वमपि लोकानाम् एतेषां न सम्भवति लोकशब्दस्तु अनुपभुञ्जानेष्वपि गन्तृषु गमयितुं शक्यते अन्येषां तल्लोकवासिनां भोगभूमित्वात् इदानीम् अग्निलोकः इति लोकशब्दप्रयोगः अन्येषां भोगभूमित्वात् प्रयुक्तः ये गच्छन्ति उपासकाः तेषां सः भोगभूमिर्नास्ति किन्तु तल्लोकवासिनाम् अन्येषां भोगभूमिः इति कृत्वा अग्निलोकं गच्छति इति तत्र प्रतिपादितम् अतः एतेषां भोगः तत्र न भवति चेदपि लोकशब्दप्रयोगः तत्र उपपद्यते अतः अग्निस्वामिकं लोकं प्राप्तः अग्निना अतिवाह्यते वायुस्वामिकं प्राप्तः वायुना अतिवाह्यते इति सर्वत्र योजनीयम् नाम अर्चिषम् अभिसम्पद्यते इत्युक्तौ अर्चिषं लोकं प्राप्य नाम अग्निलोकं प्राप्य अग्निना अतिवाह्यते तदनन्तरं वायुलोकं गच्छति खलु वायुलोकं प्राप्य वायुना अतिवाह्यते इति सर्वत्र
एवं योजना कर्तव्या। सर्वत्रापि तल्लोकं प्राप्य तल्लोक अधिष्ठातृ देवतया अतिवाह्यते इति सर्वत्र योजना कर्तव्या। कथं पुनः आतिवाहिकत्वपक्षे वरुणादिषु तत्सम्भवः विदितो ह्यधि वरुणादयः उपक्षिप्ताः विद्युतस्त्वनन्तरम् आब्रह्मप्राप्तेः अमानवस्यैव पुरुषस्य गमयितृत्वं श्रुतम् इत्यतः उत्तरं पठति। अत्र अस्माभिः योजना कृता किमिति विद्युतः अनन्तरं वरुणलोकः इन्द्रलोकः प्रजापतिलोकः इति लोकत्रयम् अस्माभिः योजितम्। किन्तु छान्दोग्यश्रुतौ किमस्ति विद्युतः अनन्तरम् अमानवः पुरुषः गमयिता इति वर्तते। एते वरुणादयः मानवरूपाः पुरुषाः एते जीवाः खलु। तर्हि इदं कथं सम्भवति अत्र इति चेत् तत्र समाधानम् उच्यते वैद्युतेनैव ततस्तच्छ्रुतेः। ततः विद्युदभिसम्भवनादूर्ध्वं विद्युदनन्तरवर्तिनैव अमानवेन पुरुषेण वरुणलोकादिषु अतिवाह्यमानाः ब्रह्मलोकं गच्छन्ति इत्यवगन्तव्यम्। वैद्युतः नाम विद्युदनन्तरं वर्तमानः अमानवः पुरुषः। नाम एवं चिन्तयतु विद्युल्लोकपर्यन्तं तत्तल्लोकाधिष्ठातृदेवताः एव आदिवाहिकाः सन्ति। विद्युल्लोकानन्तरं तु तथा विद्युल्लोकानन्तरं तु वरुणलोकः वर्तते खलु। तत्र वरुणदेवता आतिवाहिकः न भवति। इन्द्रः आतिवाहिकः न भवति। ते तल्लोके वसन्ति। आतिवाहिकाः अन्ये भवन्ति, ते अमानवाः। वरुणादिभ्यः अन्यः केचन आतिवाहिकाः सन्ति, ते एव नयन्ति इति वक्तव्यं। तत्र तथा श्रुतेः वैद्युतेनैव ततः तच्छ्रुतेः तथा श्रुतत्वात्। श्रुतिः तत्र वर्तते तान् वैद्युतात् पुरुषः अमानवः स एत्य ब्रह्मलोकं गमयति। तत्र तान् उपासकान् वैद्युतात् नाम विद्युतः अनन्तरम् अमानवः पुरुषः सः एत्य ब्रह्मलोकं गच्छति। ब्रह्मलोकं गमयति नयति इति वर्तते। अवगतं खलु। एवञ्च विद्युतः अनन्तरम् अमानवः एव पुरुषः नयति इति तस्यैव गमयितृत्वश्रुतेः। वरुणादयस्तु तस्यैव अप्रतिबन्धकरणेन साहाय्यानुष्ठानेन वा केनचित् अनुग्राहकाः इत्यवगन्तव्यम्। तर्हि वरुणलोकं प्रजापतिलोकम् इति पठनं कुतः? विद्युल्लोकादनन्तरम् अमानवः पुरुषाः एव नयन्ति चेत् मध्ये वरुणलोकम् इन्द्रलोकं प्रजापतिलोकम् इति तेषां लोकानां ग्रहणं कुतः इत्युक्तौ ते अनुग्रहं कुर्वन्ति। इदानीं गन्तव्यं चेत् मध्ये मार्गः अपेक्षते। मार्गे तत्तल्लोकाधिष्ठातृ देवतानामपि पर्मिशन् अपेक्षते खलु। इदानीं कश्चन पाकिस्तान्तः चैना गन्तुम् इच्छति लैंड भूमिमार्गेणैव। इदानीं तर्हि इण्डियाम् अतिलङ्घ्य एव गन्तव्यं। तर्हि इण्डिया पर्मिशन् स्वीकृत्य ततः गन्तव्यं खलु। एवमेव आतिवाहिकाः एव नयन्ति उपासकान्, किन्तु तत्र मध्ये पर्मिशन् दातव्यं खलु। अतः ते पर्मिशन् यच्छन्ति इति कृत्वा तेपि तथा साहाय्यं कुर्वन्ति इति कृत्वा तेषामपि तत्र तल्लोकानामपि नाम तत्र पठितम् इति। अथवा यत्किञ्चिदपि ते अपि साहाय्यं कुर्वन्ति अतिवाहने इति वा तत्र योजनीयं भवति। वरुणादयस्तु तस्यैव अप्रतिबन्धकरणेन प्रतिबन्धं न कुर्वन्ति। अप्रतिबन्धकरणेन साहाय्यानुष्ठानेन वा केनचित् अनुग्राहकाः इत्यवगन्तव्यम्। तस्मात् साधूक्तम् आतिवाहिकाः देवतात्मानः अर्चिरादयः देवतात्मानः आतिवाहिकाः न मार्गचिह्नानि न वा भोगभूमयः इति अत्र अधिकरणं सम्पन्नम्। अत्रापि सन्देहाः न सन्ति इत्येव मन्ये। खलु कार्याधिकरणं भवतु।
इदं बृहदधिकरणमस्ति, अतः श्वः पश्यामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्काम् शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।